सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा। ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं। वन्दे संस्कृतमातरम्। सुप्रभातः, सुस्वागतम्। अस्तु, पूर्वं वयं शत्रुप्रत्ययन्तरूपं प्रथमाविभक्तिमध्ये कथं भवति इति वयं दृष्टवन्तः। अद्य वयं द्वितीयाविभक्तिमध्ये कथं भवति इति पश्यामः। शत्रुप्रत्ययान्तशब्दाः विशेषणाः भवन्ति, विशेषणरूपेण प्रयोगं भवति अत्र। अतः किं भवति, विशेषणं भवति, अतः एते शब्दाः विशेषस्य लिङ्गं विभक्तिं वचनं च अनुसरति। यथा वयं द्वितीयाविभक्तिमध्ये कथं भवति, प्रथमाविभक्ति कथं भवति, पठन् पठन्तौ पठन्तः इति भवति। द्वितीयाविभक्तिमध्ये पठन्तं पठन्तौ पठतः तादृशं। लिखन् इति शब्दस्य द्वितीयाविभक्तिमध्ये प्रथमाविभक्तिमध्ये लिखन् लिखन्तौ लिखन्तः इति भवति। द्वितीयाविभक्तिमध्ये लिखन्तं लिखन्तौ लिखतः तादृशम्। अस्तु, इदानीं केचन उदाहरणानि पश्यामः। पिता पठन्तं बालकम् आह्वयति। पिता पठन्तं बालकम् आह्वयति। बालकम् इति विशेष्यं भवति अत्र। बालकम् इति द्वितीयाविभक्ति एकवचने। तादृशमेव पठन्तम् इत्यपि द्वितीयाविभक्तिमध्ये भवति। एकवचनरूपम्। अस्तु, अतः पिता पठन्तं बालकम् आह्वयति। वाट् इस् द मीनिङ्ग्? द फादर् इस् कालिङ्ग् द बाय् who is reading. Okay, the boy who is reading is being called by his father. Sorry, that is karmani. So that is what it is. Okay, pita pathantam. So while the boy was reading, at that time the father is calling. शिक्षकः हसन्तौ बालकौ पश्यति। हसन्तौ बालकौ, द्वे बालकौ स्तः तत्र, अतः हसन्तौ बालकौ इति। द्विवचनमध्ये शिक्षकाः क्रीडतः बालकान् आह्वयति। बालकान् बहुवचने अस्ति, अतः क्रीडतः बालकान्। तादृशं स्मरति। द्वितीयाविभक्तिमध्ये कथं भवति, तस्य रूपं वदतु। स्मरति। स्मरन्तं स्मरन्तौ स्मरतः। सम्यक्। लिखति। लिखन्तं लिखन्तौ लिखतः। सम्यक्। कोदि भगिनी, वहति। वहतं वहन्तौ वहन्तं वहन्तौ वहतः। बध्नाति। वहन्तं बध्नाति। क्षम्यतां, किं भगिनि? बध्नाति। बध्नाति वा? बध्नन्तं बध्नन्तौ बध्नतः। सम्यक्। अनन्तरं शृणोति। शृण्वन्तं शृण्वन्तौ शृण्वतः। सम्यक्।
सो द्वितीयाविभक्तिमध्ये एतादृशमेव भवति अस्तु अनन्तरं केचन उदाहरणानि पश्यामः जनाः वनं गच्छन्तं रामम् अवलोक्य रुदितवन्तः अस्तु वा अत्र जनाः वनं गच्छन्तं रामम् अवलोक्य रुदितवन्तः अत्र विशेष्यं किं विशेषणं किम् विशेष्यं रामं विशेषणं गच्छन्तं सम्यक् सम्यक् अस्तु अस्तु अनन्तरम् आरक्षकाः अपहरन्तं चोरं बद्धवन्तः अत्र चोरम् इति किं भवति विशेष्यं विशेष्यम् अपहरन्तम् इति विशेषणं विशेषणम् आरक्षकाः इति बहुवचने अस्ति किल अत्र एकवचने परिवर्तयतु आरक्षकः अपहरन् चोरः वदतः वदति भगिनी वदतः गोदी भगिनी भवती वदतु आरक्षकः अपहरन् चोरं न श्रूयते बद्धति वा भगिनी बद्धति वा न भगिनी ಇದು ಕೀನ್ ಸತ வருது உங்களோடலேருந்து கோதி पुरतः पृष्ठतः सर्वत्र वृक्षाः सन्ति तत्र चिक्रोटः अनेकानि पक्षि आगच्छति क्षम्यतां भगिनि चिन्ता मास्तु अत्र भवती किं कृतवती अत्र आरक्षकः अपहरन् इति भवती वदति किल आरक्षकः एकवचने भवति अपहरन् कथं भवति तत्र अपहरन्तं चोरम् एव भवति किल तत्र किमर्थं परिवर्तनं भवति द्वितीयाविभक्तिमध्ये एव भवति किल सो आरक्षकः अपहरन्तं चोरम् अत्र किं भवति बद्धवन्तः बद्धवान् आम् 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 भगिनि क्षम्यताम् so when I say make it convert it to ekavachanam that does not mean if there is something in dvitiya vibhakti you have to change that. Don't change what is there in dvitiya vibhakti. Only arakshakaha is going to become arakshakaha. So there should be no confusion in that. Okay. सः पतन्तं बालं दृष्ट्वा हसितवान् सः पतन्तं बालं दृष्ट्वा हसितवान् अत्र बालम् इति विशेष्यं पतन्तम् इति विशेषणम् अस्तु and always when there is a दृष्ट्वा इति त्वा प्रत्ययान्तरूपं त्वा प्रत्ययान्तरूपस्य पूर्वं किं भवति सर्वदा द्वितीया विभक्ति एव भवति अस्तु एकनिमिषम् अस्तु अनन्तरं भवान् क्रीडतः बालकान् पश्यतु अत्र विशेष्यं किं विशेषणं किम् बालकान् विशेष्यं क्रीडतः विशेषणं बहु सम्यक् अत्र द्वितीया विभक्ति मध्ये वचनं किम् अत्र
बहुवचनं बहुवचनं सम्यक् क्रीडतः बालकान् सो भवान् क्रीडतः बालकान् पश्यतु अस्तु लिखतः छात्रान् मा आह्वय लिखतः छात्रान् ये छात्राः लिखितवन्तः लिखन् अस्ति तं न आह्वय इति लिखतः छात्रान् अत्रापि बहुवचने एव अस्ति सम्यक् उत्तरं वदतः बालकान् आचार्यः श्लाघितवान् अत्रापि वदतः बालकान् बालकान् इति विशेष्यं वदतः इति विशेषणं बहुवचने अस्ति उत्तरम् अजानन्तं छात्रं गुरुः उत्थापितवान् ओके सो अजानन्तम् इति द्वितीया विभक्ति छात्रम् अस्तु भगिनी अजानन्तम् इत्युक्ते किं भगिनी न जानाति उत्थापितवान् अर्थं किं भगिनी उत्थापितवान् इत्युक्ते स्टाण्ड् अप् मेड् टु स्टाण्ड् ओ अस्तु अस्तु धन्यवादः अस्तु एतावता स्पष्टं किल अस्तु आं भगिनी केचन विशेषक्रियापदानि अपि वयं पश्यामः अत्र रामः गच्छति इति क्रियापदमस्ति बालकं दृष्टवान् अत्र किं भवति रामः गच्छन्तं बालकं दृष्टवान् द्वितीया विभक्ति रामः गच्छन्तं बालकं क्रियापदानि विशेषक्रियापदानि तु नास्ति अत्र टङ्कणदोषं भवति अत्र अस्तु गच्छन्तम् अनन्तरं भगिनी किमर्थं गच्छन्तं भगिनी गच्छन् सम्यक् नास्ति वा गच्छन्तं बालकं द्वितीया विभक्ति किल शत्रुप्रत्ययान्तरूपं द्वितीया विभक्ति मध्ये कथं भवति गच्छन्तम् इति किल अस्तु जपं डैश् करोति भक्तान् देवः अनुग्रहीतवान् अत्र किं भवति कुर्वन्तं जपं कुर्वन्तं भक्तान् कुर्वतः भगिनी वदतु कुर्वतः भक्तान् देवः अनुग्रहीतवान् बहुवचनं सम्यक् बहुवचने प्रथमा विभक्ति मध्ये कथं भवति प्रथमा विभक्ति कुर्वन्तं प्रथमा विभक्ति प्रथमा कुर्वन् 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 कुर्वन्तौ कुर्वन्तः कुर्वन्तः कुर्वन्तं कुर्वन्तौ कुर्वतः कुर्वतः सम्यक् अतः जपं कुर्वतः भक्तान् देवः अनुग्रहीतवान् इति अनन्तरं न्यायं डैश् अनुसरति अधिकारिणः सर्वे आद्रियते न्यायम् अनुसरितम् अधिकारिणः सर्वे आद्रेयते अनुसरन्तम् अनुसरन्तं न अधिकारिणः इति बहुवचने अस्ति अतः अनुसरतः सम्यक् न्यायम् अनुसरतः अधिकारिणः सर्वे आद्रियते श्लोकं पठति इति भवति छात्रम् अध्यापकः श्लाघितवान् किं भवति अत्र श्लोकं पठितं छात्रम् अध्यापकः श्लाघितवान् पठितम् इति भवति वा पठन्तं क्षम्यताम् भगिनी तृतीय वाक्ये
न्यायम् अनुसरतः अधिकारिणः तद् एकवचनं वा बहुवचनं वा? अधिकारिणः न इति बहुवचनं दीर्घ अधिकारी अधिकारिन् ओ शब्दम् अस्ति अस्तु आम् अधिकारी अस्तु अस्तु श्लोकं किं भवति किम् उक्तवन्तः भवन्तः अहमपि विस्मृतवती श्लोकं पठितुं एकवारं पुनः चिन्तयतु पठन्तं पठन्तं श्लोकं पठन्तं छात्रम् अध्यापकः श्लाघितवान् इति अत्र अपहरति इति भवति आरक्षकाः गृहीतवन्तः अपहरतः आरक्षकाः गृहीतवन्तः अपहरतः तादृशं भवति वा भगिनि अपहरन्तम् आरक्षकाः गृहीतवन्तः वा भगिनि? सम्यक् अपहरन्तं न अपहरतः एव भवति न बहुवचनम् ओ आम् आम् अपहरतः आम् अस्तु अत्र भगिनि पुनः वदतु त्रय वाक्यं दोषमस्ति भगिनि वदतु भगिनि पुनः पुनः वदतु त्रीणि वाक्यं तृतीयवाक्यं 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 किं भवति अत्र अधिकारिणः एकवचनम् अधिकारिणः इति बहुवचनमस्ति अधिकारी अधिकारिन् शब्द नकारान्तशब्दम् अधिकारिन् शब्दं भवति तस्य किं प्रथमं शब्दं भगिनि किं शब्दम् अधिकारिन् गुणिन् अस्ति किल तादृशम् ओके ओके नकारान्त गुणिन् गुणी गुणिनः गुणी गुणिनः तादृशमेव अधिकारी अधिकारिणो धन्यवादः। अधिकारिणः तादृशम् अस्तु अत्र टङ्कनदोषम् अस्ति एतत् स्लैड् मध्ये अनेकानि टङ्कनदोषमस्ति अस्तु अत्र अपहरतः आरक्षकाः गृहीतम् अपहरतः अस्तु अनन्तरम् अस्तु स्पष्टं किल I want you to get the concepts correct avladhan so that much is clear so we'll go to the next one shatra pratyayah napunsakalinge katham bhavati iti prathama एवं द्वितीया विभक्ति मध्ये कथम नपुंसकलिंगे भवति तृतीया विभक्तितः तु पुल्लिंगं नपुंसकलिंगम् एकमेव समानमेव किल अत्र नपुंसकलिंगं पठन् इति शब्दमस्ति किल पठन् पठ् धातोः शत्रुप्रत्यय नपुंसकलिंगे पठत् पठति पठन्ति द्वितीया विभक्ति अपि पठत् पठति पठन्ति तादृशम् माय गॉड अस्तु सो पठत् पठति पठन्ति तत्र पठन्ति अपि क्रियापदं रूपेण एव भवति किल पठ् धातोः लट्लकार बहुवचनरूपं यथा भवति तादृशमेव पठन्ति किन्तु कथं वयं एक डिफरेन्स् वयं कर्तुं शक्नुमः पठन्ति इति लट्लकाररूपे अपि बहुवचने एतादृशमेव भवति किल पठन्ति पठति पठतौ पठन्ति तादृशमेव भवति किल पठतः पठन्ति पठति पठतः पठन्ति एव भवति हियर आल्सो इट इज पठन्ति सो हाउ डू यू डिफरेंशिएट हाउ विल यू डिफरेंशिएट whether it is shatra pratyayah or it is latlakara roopam
How will you differentiate between the two? Based on the karta, Bhagini. No, it is based on the usage. It's based on the usage. Okay. Say balakah pathati va balakaha pathanti. Here it is a kriya padam, right? If I say शिक्षकः what anything with the napunsakalingam, what will come? Pathanti mitrani iti bhavati, suppose, for example. Okay, pathanti mitrani, शिक्षकः पठन्ति मित्राणि पश्यति इति भवति चेत् तत्र पठन्ति इति विशेषणरूपेण एव भवति अत्र, राइट? मित्राणि becomes the विशेष्यं, पठन्ति becomes the विशेषणं. That is how we will see, and it is not related to the karta, right? Pathanti is a visheshanam which is related to the mitrani and not to the shikshakah. Okay, so shikshakah, what is it? He is pashyati. Shikshakah pashyati. Shikshakah pathanti iti bhavati va? Na. Clear? So based on the based on how it is being used, okay, on the context, you have to differentiate between it. இப்போ பகுவச்சனத்துல शिक्षकाः அப்படினா பஷ்யந்தி. Pashyanti. So verb da maro. The verb is only affected. இது Pathanti வந்து is not அட்ஜெக்டிவா affected. எடுத்துட்டு பார்க்கணும். விசேஷணம். Correct. Okay. लट्लकारे क्रियापदम् अन्ते आगच्छति किल महोदय? किं भगिनि? Sorry. क्रियापदं सर्वदा अन्ते एव भवति. परन्तु शत्रुप्रत्यये विशेषणरूपेण मध्ये आगच्छति. किन्तु अस्माकं संस्कृते तु तादृशं न भवति किल? Whatever order you want, you can change the order. But it makes sense, right? So in case it is jumbled up also, say for example you find this in a shloka or something, then we have to find out how it is. For example, I'm just telling you. Okay. Say. So this much is clear. So it is pathat, pathati, pathanti. Astu. उदाहरणानि उद्याने पुष्पं विकसत् अस्ति. सो उद्याने किं भवति? पुष्पं विकसत् अस्ति, प्रथमा विभक्ति मध्ये. अस्तु. वृक्षात् पतन्ति फलानि बालाः संगृह्णन्ति. अत्र फलानि इति बहुवचने अस्ति, अतः पतन्ति. ओके. सो अत्र पतन्ति इति विशेषणरूपेण भवति द्वितीया विभक्तिः. अस्तु. सो दिस् मच इस् क्लियर्. इदानीं वदतु गच्छति. वदतु कोदे भगिनी. भगिनी, प्रथमा विभक्ति वा द्वितीया विभक्ति भेदं कथं ज्ञातुं शक्यते? पठत् एव कर्ता भवति चेत् निश्चयेन प्रथमा विभक्ति मध्ये एव आगच्छति. अत्र उद्याने इति सप्तमी. पुष्पं विकसत् अस्ति, पुष्पम् अस्ति इति भवति. कीदृशः पुष्पम् अस्ति? विकसत् अस्ति किल? पुष्पम् इति कर्ता भवति, अस्ति इति क्रियापदम् अस्ति. पुष्पम् अस्ति, that is the core. What is the main thing? पुष्पम् अस्ति. Where is the पुष्पम्? उद्याने पुष्पम् अस्ति. कीदृशं पुष्पम् अस्ति? विकसत् पुष्पम् अस्ति. अतः विकसत् इति पदं पुष्पम् इति पदस्य वैशेष्यं वदति किल? अतः विकसत् इति प्रथमा विभक्ति मध्ये एव भवति. अस्तु वा? Bhagini, we can change this udyane vikasat pushpam asti also we can change, no? विकसत् पुष्पम् अस्ति इति वा? पुष्पम्, this makes it very clear, no?
You change the order, no problem. Okay, it is going to be the same only. So in Sanskrit we don't have any problem, you can change it. Okay, but here the understanding is easy for us. Pushpam, how is the pushpam? It is blooming. Okay, so that is what. So how is the pushpam? It's a blooming one, right? So that is why we are saying pushpam vikasat asti. The pushpam, the flower has bloomed. Where? In the garden. That's what we are saying here. That is why we have put it like this. If you say udyane vikasat pushpam asti, no problem. No problem. But this gives you the correct meaning. But while selecting the correct vibhakti, slight confusion is there, I think so. Vikasat. A little bit in the beginning you will have, slowly you will come to understand this. This will be the normal usage. As we go forward, you will see that this is becoming a very normal usage. Okay. Okay. Like we say, बालकः पठन् अस्ति. So he is reading. Okay, he is reading. Even though here we are not saying that there are two things which are happening at the same time is what we learned. But we say बालकः पठन् अस्ति. So the two things here are what? One is asti, he is there. What is he doing? He is studying. Okay, so that is why पठन् अस्ति. बालकः पठन् अस्ति. Okay, पठन् बालकः अस्ति doesn't make much sense. If we, I mean, the way we look at it, it doesn't make much sense. So बालकः पठन् अस्ति, yes, he is studying. He is studying. Okay, so this along with asti, we use this a lot of times. We use. अस्तु, अत्र अभ्यासः अस्ति. गच्छति. वदतु प्रथमा विभक्ति, द्वितीया विभक्ति. गच्छत्, गच्छति, गच्छन्ति. सम्यक्. गच्छत्, गच्छति, गच्छन्ति. प्रथमा विभक्ति, द्वितीया विभक्ति समानमेव. समानं. लिखति. लिखत्, लिखति, लिखन्ति. लिखत्, लिखति, लिखन्ति. सम्यक्. ददत्. विशेषक्रियापदमस्ति किल, ददत्. ददन्, ददति, ददन्ति. किं भगिनि? ददन्. ददत् वा ददन् वा? समानं. ददत्, ददत्, ददति, ददन्ति. ददत्, ददति, ददन्ति. अस्तु. ददत्, ददति, ददन्ति वा ददति? अस्तु वा? ददति. Usually we say dadati only. Dadat, dadati, dadati. Okay, hrasvam. In dvivachanam it is dirgham. In bahuvachanam hrasvam eva. Astu, dadat, dadati, dadati va dadati. Okay. Then badhnati. भगिनी पुनः एकवारं कृपया वदतु भगिनी, अहं न अवगच्छामि. ददत्, ददति दीर्घं, ददति ह्रस्वम्. अत्र ति ह्रस्वम्. ददन्ति अपि वक्तुं शक्यते, किन्तु एतत् ददन् इति शब्दं न भवति. तत् वक्तुं शक्यते एव. लिङ्गे अपि ददति एव वा? ददति. अस्तु अस्तु. अनन्तरं बध्नाति. बध्नत्, बध्नत्, बध्नति, बध्नन्ति. बध्नत्, बध्नति, बध्नन्ति. समानं. शृणोति. शृण्वत् भगिनि. शृण्वति, शृण्वन्ति. अस्तु. अनन्तरं प्रथमा एवं द्वितीया विभक्ति नपुंसकलिङ्गे कथं भवति इति केचन उदाहरणानि पश्यामः. यानं गच्छत्. ओहो,
action. यानं गच्छत् धूमं वमति. दृश्यते वा? भगिनि. यानं गच्छत् धूमं वमति. अत्र वदतु. यानं गच्छन्ति धूमं वमति. यानं गच्छन्ति वा? बहुवचने. यानानि गच्छन्ति. यानानि गच्छन्ति. अत्र किं विभक्ति अस्ति? प्रथमा वा द्वितीया वा? प्रथमा. अतः यानानि गच्छन्ति इति वदति चेत् वमति इति किं भवति? वमन्ति. यानानि गच्छन्ति धूमं वमन्ति. वमन्ति. सम्यक्. अनन्तरं बालकः क्रीडत् मित्रम् आह्वयति. बहुवचने. अत्र क्रीडत् इति किं भवति? प्रथमा वा द्वितीया वा? किं विभक्ति मध्ये अस्ति? द्वितीया. सम्यक्. बहु सम्यक्. अनन्तरं वदतु. बालकः क्रीडन्ति मित्राणि आह्वयति. सम्यक्. आह्वयति एव. बालकः न भवति. अस्तु. सः क्षालयन्ति वस्त्राणि नीत्वा प्रसारयति. अत्र क्षालयन्ति वस्त्राणि. ओके. एकवचने परिवर्तनं करणीयं वा भगिनि? एकवचने करोतु. सः क्षालयत् वस्त्रं नीत्वा प्रसारयति. वस्त्रं नीत्वा प्रसारयति. सम्यक्. बहु सम्यक्. उद्याने विकसन्ति पुष्पाणि पश्यन्तः जनाः सन्तोषम् अनुभवन्ति. उद्याने विकसत् पुष्पं पश्यन्तः जनाः सन्तोषम् अनुभवन्ति. सम्यक्. अत्र विकसन्ति पुष्पाणि इति नपुंसकलिङ्गे भवति. पश्यन्तः जनाः. पश्यन्तः इति किं? व्याकरणं किं? पश्यन्तः बहुवचनं. जनाः पश्यन्ति. व्याकरणं किं? पूर्णतया वदतु भगिनि. पूर्णतया वदतु. पश्यन्तः जनाः इति भवति किल? तस्य व्याकरणं वदतु. बहुवचनम् अस्तु. विभक्ति किं? विभक्ति रूपं किं? पश्यन्तः प्रथमा विभक्ति बहुवचनं. जनाः प्रथमा विभक्ति बहुवचनं. सम्यक्. सन्तोषं तादृश. पश्यन्तः जनाः एव. वदतु कोदि भगिनि. जनाः विशेष्यं, पश्यन्तः विशेषणम्. अस्तु. एनिथिङ्ग् एल्स्? दिस् इस् अगेन् शत्रुप्रत्ययः पुल्लिङ्गः बहुवचनम्. पश्यन् पश्यन्तौ पश्यन्तः किल? पश्यन्तः. अत्र पश्यतु. अत्र नपुंसकलिङ्गे अपि भवति. अत्र शत्रुप्रत्ययः पुल्लिङ्ग शत्रुप्रत्ययान्तरूपमपि भवति अत्र. क्लियर्? सो बोत् हेव् बीन् यूस्ड् इन् दिस् सेण्टेन्स्. उद्याने विकसन्ति पुष्पाणि. विकसन्ति इति नपुंसकलिङ्गं, शत्रुप्रत्ययान्त बहुवचनरूपं. तादृशमेव पश्यन्तः अपि बहुवचन पुल्लिङ्गशत्रान्तरूपं किल? अनन्तरं लिखतः छात्रान् मा आह्वय. लिखन्ति
छात्रान् मा आगय अहम् अत्र पुल्लिङ्ग एव भवति। लिखतः छात्रान् इति पुल्लिङ्गे एव भवति किल। छात्रः इति पुल्लिङ्गशब्दमेव किल। सो लिखतः इति लिखन्तः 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 वा लिखतः इति द्वितीया विभक्ति बहुवचनरूपमेव भवति। अस्तु अत्रापि टङ्कनदोषं भवति। अनेकानि टङ्कनदोषम् अहं कृतवती। अस्तु पुनः वदतु। अस्तु अनन्तरं मोहनः डैश् यानं दृष्टवान् गच्छति इति भवति। अत्र नपुंसकलिङ्गे प्रथमं मोहनः गच्छत्यानं दृष्टवान्। सम्यक् बहु सम्यक् गच्छत्यानं दृष्टवान्। अनन्तरं वृक्षात् पतति आम्रफलम् अहं खादितवान्। वृक्षात् पतत् आम्रफलम् अहं खादितवान्। बहु सम्यक्। अनन्तरं शब्दं डैश् यन्त्रं किञ्चित् समीकरोतु। करोति इति भवति। करोति तस्य नपुंसकलिङ्गरूपं छत्रप्रत्ययान्तरूपं किं भवति। शब्दं कुर्वन्ति यन्त्राणि किञ्चित् समीकरोतु। यन्त्राणि न अस्ति किल अत्र यन्त्रमेव यन्त्रं तत्र किं भवति। कुर्वन्ति भगिनि यन्त्रम् एव भवति किल एकवचनरूपमेव। कुरुतः न करोत् अहं प्रयत्नं करोतु कुर्वत् सम्यक् कुर्वत्। अनन्तरं डैश् पाठयति श्लोकं छात्रः जानाति। पाठयति इति भवति। पाठयत् श्लोकं छात्रः जानाति। सम्यक् बहु सम्यक्। अनन्तरम् आकाशे नक्षत्राणि स्फुरति सन्ति। आकाशे नक्षत्राणि स्फुरन्ति सन्ति। बहु सम्यक् सम्यक्। अनन्तरं वयं सन्धिविषये पश्यामः। सन्धिविषये वयम् एतानि विषयानि दृष्टवन्तः एव। सन्धि इत्युक्ते वर्णानाम् अतिशयितः सन्निधे यः विकारः भवति सः सन्धिः इति। विकाराः चतुर्विधाः भवन्ति। आदेशः, आगमः, लोपः, प्रकृतिभावः। अस्तु। सो आदेशः इत्युक्ते शत्रुवत् एकस्य वर्णस्य स्थाने अन्यस्य वर्णस्य उदयः। आगमः इत्युक्ते मित्रवत् स्थितस्य वर्णस्य पार्श्वे अन्यवर्णस्य उत्पत्तिः। एकः वर्णः अस्ति तस्य पार्श्वे एव अन्यवर्णः अपि आगच्छति तत् आगमः इति भवति। लोपः इत्युक्ते वर्णस्य अदर्शनं न द्रष्टुं शक्यते। प्रकृतिभावः इत्युक्ते यत्र सन्धि निमित्तम् अस्ति किन्तु निमित्तं चेदपि तत्र सन्धिः न सम्भवति तदेव प्रकृतिभावः। अस्तु। अनन्तरं क्षम्यतां भगिनि एकनिमिषम्। लोपः सदैव विसर्गः एव भवति वा भगिनि। आं विसर्गः एव प्रायः लोपः विसर्गः एव भवति। अत्र स्वराः विषये वयं पठितवन्तः। स्वतन्त्रतया उच्चार्यमाणः वर्णः स्वरः इति। अ आ इ ई उ ऊ ऋ ऋ लृ ए ऐ ओ औ अं अः इति
स्वराः भवन्ति। अत्र ह्रस्वस्वराः पञ्चह्रस्वस्वराः भवन्ति। अ इ उ ऋ लृ। दीर्घस्वराः आ इ उ ऋ ए ऐ ओ औ इति। प्लुतस्वराः अपि अ इ उ त्रिमात्राकालेन भवति चेत् प्लुतस्वराः भवन्ति। अनन्तरम् अनुस्वारः अङ्, विसर्गः अह इति। एते वयं दृष्टवन्तः। व्यञ्जनानि कवर्गः क ख ग घ ङ कवर्गः च छ ज झ ञ च वर्गः ट ठ ढ ढ ण ट वर्गः त थ द ध न त वर्गः प फ ब भ म इति प वर्गः। एते वर्गीयव्यञ्जनानि सन्ति। य र ल व श ष स ह इति अवर्गीयव्यञ्जनानि भवन्ति। अनन्तरं क ख च छ ट ठ त थ प फ श ष स एते कर्कशव्यञ्जनानि भवन्ति। अन्य सर्वत्र मृदुव्यञ्जनानि। अनन्तरं पञ्चम अक्षराणि ञ ङ न न म अनुनासिकाः भवन्ति। एते वयं पूर्वस्मिन् वर्गे एव दृष्टवन्तः। अनन्तरं वयं जश्वसन्धिविषये अपि दृष्टवन्तः। जश्वसन्धि किं भवति अत्र? अनुनासिकानि वर्गीयपञ्चमवर्णान् विहाय पदान्ते स्थितस्य वर्गीयव्यञ्जनस्य अनन्तरं स्वरः वा मृदुव्यञ्जनं भवति चेत् वर्गीयव्यञ्जनस्य स्थाने तत्तद्वर्गीय तृतीयव्यञ्जनम् आदेशो भवति किल। वर्गीयव्यञ्जनम् अनन्तरं स्वरः वा मृदुव्यञ्जनं भवति चेत् वर्गीयतृतीयव्यञ्जनं भवति। कथं भवति इति वयं दृष्टवन्तः। अत्र वाक् ईशः इत्युक्ते वाक् ईशः। वाक् इति ककारः भवति, पदान्ते ककारः भवति, अनन्तरम् इ इति स्वरः भवति। अतः क वर्गस्य तृतीयवर्णः ग, वाग् ईशः इति भवति। अच् वर्णाः इति भवति चेत् चकारः अस्ति, चकारस्य अनन्तरं किं भवति अत्र? वकारः। वकारः इति मृदुव्यञ्जनं भवति। अतः च इति च वर्गस्य तृतीयव्यञ्जनं तृतीयवर्णः ज, अतः अज् वर्णाः इति भवति। एते विषयाः वयं दृष्टवन्तः। अद्य वयं श्चुत्वसन्धिविषये पश्यामः। श्चुत्वसन्धि इत्युक्ते किं? श्चु इति शकारः अनन्तरं च वर्गः। ओके, दट् इस् द मीनिङ्ग्। श्चुत्व इति भवति किल, तत्र श्चु इत्युक्ते शकारः अनन्तरं च वर्गस्य च वर्गः च छ ज झ ञ। श्चुत्वसन्धिमध्ये किं भवति? पदान्ते स्थितस्य सकारः भवति चेत् सकारस्य अनन्तरं शकारः भवति चेत् सकारस्य स्थाने शकारः आगच्छति। तादृशमेव त वर्गः भवति, त वर्गस्य अनन्तरं च वर्गः भवति चेत् त वर्गस्य स्थाने च वर्गः आदेशो भवति। अस्तु वा? त अस्ति चेत् अनन्तरं च भवति चेत् तकारस्य स्थाने चकारः। थ अनन्तरं च वर्गः भवति चेत् थकारस्य स्थाने छकारः। द अस्ति अनन्तरं च वर्गः भवति चेत् दकारस्य स्थाने जकारः। ध अस्ति अनन्तरं च वर्गः भवति चेत् धकारस्य स्थाने झकारः। न अस्ति अनन्तरं च वर्गः भवति चेत् नकारस्य स्थाने ञ इति आगच्छति, आदेशः भवति। अस्तु वा? सो सकारः अनन्तरं शकारः भवति चेत् शकारः, सकारः अनन्तरं च वर्गः भवति चेत् अपि शकारः,
त वर्गः अनन्तरं शकारः वा च वर्गः भवति चेत् च वर्गस्य आदेशो भवति। अस्तु वा? उदाहरणानि हरिष्येते इति भवति। हरिष्येते, हरिस् इस् सकारः, अनन्तरं शेते शकारः आगच्छति। सो सकारः अनन्तरं शकारः भवति चेत् किम् आदेशः भवति तत्र? शकारस्य आदेशः। अतः सकारस्य स्थाने शकारस्य आदेशो भवति। सकारस्य स्थाने शकारः आगच्छति। अतः हरिष् शेते इति परिवर्तनं भवति। सत् चित् इति अस्ति। तकारः तवर्गस्य तकारः अस्ति, अनन्तरं चित् इति भवति। चित् इति च वर्गः, तवर्गः अनन्तरं च वर्गः भवति। अतः तकारस्य स्थाने किं भवति? तत् वर्गस्य। तत्र तकारः अस्ति, प्रथमं च, अतः च वर्णस्य आदेशः भवति अत्र। अतः सच् चित् इति भवति। अस्तु वा? स्पष्टं वा? आं भगिनि। एतत् टेबल् मनसि स्थापयतु, इट् बिकम्स् ईज़ि। अस्तु, केचन अभ्यासः कुर्मः। सत् जनः, सज्जनः इति अस्ति। वयं एकवारं स इत् इज् नः इति भवति। सज्जनः इति आगच्छति। सो सज्जनः, अत्र तकारः अस्ति, अनन्तरं जकारः अस्ति। जकारः कीदृशः व्यञ्जनं भवति? वयं इज् इति तस्य व्यञ्जनस्य नाम किं? लैक् मृदुव्यञ्जनं, कर्कशव्यञ्जनं वा मृदुव्यञ्जनं वा तादृशं। जकारः मृदुव्यञ्जनम् अस्ति। तकारः इति तवर्गीय वर्गीयव्यञ्जनमस्ति। वर्गीयव्यञ्जनस्य अनन्तरं मृदुव्यञ्जनं भवति चेत् किं सन्धि भवति अत्र? जष्ट्वसन्धि भवति। अतः जकारः मृदुव्यञ्जनमस्ति, अतः तकारस्य स्थाने दकारः आगच्छति। ओके? अनन्तरम् इदानीं पश्यतु, दकारः इति तवर्गे भवति, जकारः इति च वर्गे आगच्छति। अतः किं भवति? दकारस्य स्थाने जकारस्य आदेशः भवति। अतः इदानीं श्चुत्वसन्धि भवति। सज्जनः इति भवति। अंडर्स्टूड? अत्र पश्यतु, जष्ट्वसन्धि निमित्तम् अस्ति चेत्, जष्ट्वसन्धेः निमित्तम् अस्ति चेत् निश्चयेन जष्ट्वं करणीयम्। अनन्तरमेव श्चुत्वं वा ष्टुत्वं वा यत् भवति तत् करणीयम्। प्रथमे जष्ट्वसन्धेः निमित्तमस्ति चेत् निश्चयेन जष्ट्वं करणीयम्। अस्तु वा? अनन्तरं तत् ज्ञात्वा इति अस्ति। ज्ञ इति भवति। ज्ञ इति संयुक्ताक्षरमस्ति किल? जकारः अनन्तरं ञकारः आगच्छति तत्र। ज्ञ इति कथं भवति? ज्ञ इति रूपं कथम् आगच्छति? जकारः अनन्तरं ज्ञ, च छ ज झ ज्ञ। अतः त इत् ज्ञ। ज्ञ प्रथमाक्षरं किम्? इज् किल? ज
आत्वा इति भवति. अतः तत्र किं भवति? तकारः अस्ति, अनन्तरं जकारः. क्लियरा? स्पष्टं वा? स्पष्टं. जकारः अस्ति. अत्र जकारः किं वर्गं भवति? च वर्गं. मृदुव्यञ्जनमपि भवति किल? अतः तत्र किं भवति? जष्ट्वं भवति. तत् तकारस्य स्थाने दकारः. त वर्गस्य तृतीय अक्षरं किं भवति? दकारः. अतः दकारः. ज्ञात्वा इति जष्ट्वम्. अनन्तरं दकारस्य स्थाने जकारः आगच्छति. श्चुत्वम् अत्र भवति. अस्तु वा? अतः तच् ज्ञात्वा इति भवति. एतत् स्पष्टं वा? This is an important example which usually we get confused because there is a samyuktaksharam over there. Is this clear? Why nya is giving an effect over there? Because nya is a samyuktaksharam which has got ij then nya. So ij is there. So that is why what is happening when ij is there. Okay. So when ij is there, oh my god, my battery is getting low. Okay. So when ij is there, what is happening? Ij is in cha vargam, right? It is in cha vargam. So that is why when दकारस्य स्थाने जकारः आगच्छति. Okay, this is clear for you, very important. अनन्तरं केचन उदाहरणानि पश्यामः. हरिस् शेते इति भवति. हरिस् शेते सकारः अस्ति, अनन्तरं शकारः अस्ति. सकारस्य स्थाने किं भवति? शकारः. अतः हरिस् सकारस्य स्थाने शकारः. अतः हरिष्येते. लक्ष्मणश्च लक्ष्मण इश् च लक्ष्मणश्च. सकारः अनन्तरं चकारः. अतः शकारः. नेक्स्ट मरुत् अधिकं चलति. तकारः अनन्तरं च वर्गः. तकारस्य स्थाने च वर्गस्य प्रथमाक्षरं किं भवति? च. अतः मरुच् चलति. तकारः चकारः चकारः आगच्छति. शरत् चन्द्रः. शरत् तकारः अनन्तरं च वर्गः. अतः तकारस्य स्थाने चकारः आदेशः भवति. शरच्चन्द्रः. अनन्तरं मृत् शकटिका. अत्र मृच् शकटिका. तकारस्य स्थाने चकारः. ओके, हियर there is one more sandhi which will happen after this. We have still not learnt, so I am not telling you about that. Okay, the rupam will change after that. So right now only for chutva sandhi what is necessary we are doing only that. Okay, that is again the next sandhi which is happening, but I don't want to go into that now. We will learn the same example when we are doing that. So next, कस् अधिकं चन. कश्चन सकारस्य स्थाने शकारः. तत् अधिकं चिन्तयम्. तत् चिन्तयम्. तकारस्य स्थाने चकारस्य आदेशो भवति. कियत् चिरं. कियच् चिरं. तकारः तकारस्य अनन्तरं च वर्गः अस्ति. अतः तकारस्य स्थाने
चकारः। सम्यक् अस्तु। ष्टुत्वसन्धि। ष्टुत्वं स्पष्टं वा? स्पष्टं स्पष्टं वा न वा? स्पष्टं भगिनि, स्पष्टम्। अस्तु। अनन्तरं ष्टुत्वसन्धि। ष्टुत्वसन्धि वयं पठितवन्तः। इदानीं ष्टुत्वं। ष्टुत्वम् इत्युक्ते शकारः। सी दिस् बोत् आर् आल्मोस्ट् सिमिलर्। ओके, शकारः अनन्तरं ट वर्गः। सो शकार ष्टु इत्युक्ते शकारः, टु इत्युक्ते ट वर्गः। अतः ट ठ ड ढ ण इति ट वर्गः। समानमेव अत्रापि सकारः अस्ति, सकारस्य अनन्तरं शकारः भवति चेत् सकारस्य स्थाने शकारस्य आदेशो भवति। समानं त वर्गः भवति, त वर्गस्य अनन्तरं ट वर्गः भवति चेत् त वर्गस्य स्थाने ट वर्गस्य आदेशो भवति। अस्तु वा? सकारः अनन्तरं शकारः भवति चेत् शकारः, सकारः अनन्तरं ट वर्गः भवति चेदपि शकारः एव, त वर्गः अनन्तरं शकारः वा ट वर्गः भवति चेत् ट वर्गः भवति। अस्तु वा? बालषष्ठः। सकारः अनन्तरं शकारः, अतः सकारस्य स्थाने शकारः आदेशो भवति। बालषष्ठः। तत् टीका। तकारः अनन्तरं टकारः, तकारस्य स्थाने टकारस्य आदेशः भवति। अतः तत् टीका इति तस्य रूपं भवति। अनन्तरम् उत्डयते। उत्डयते। अत्र तकारः अस्ति, डकारः अस्ति। डकारः किं भवति? मृदुव्यञ्जनं भवति। अतः तद् उद् अनन्तरं डयते, जष्ट्वसन्धि भवति अत्र। तदनन्तरं ष्टुत्वम् उ इड् ड। सो उड्डयते इति तस्य रूपं भवति। यत्र जष्ट्वसन्धेः भवितुमर्हति तत्र निश्चयेन जष्ट्वं करणीयम्। पतत् डमरुकम्। अत्र पतत् अनन्तरं ड अस्ति, इत् अनन्तरं ड अस्ति। समानं डकारः मृदुव्यञ्जनं भवति। अतः तत् तकारस्य स्थाने दकारः। पतद् अनन्तरं डकारः द इति तवर्गस्य अक्षरं भवति, अनन्तरं ड। अतः ड इति ट वर्गस्य वर्णः भवति। अतः डकारः। अस्तु वा? केचन उदाहरणानि पश्यामः। बृहत् अधिकं टीका। तकारस्य अनन्तरं टकारः, अतः तकारस्य स्थाने टकारः। बृहत् टीका। उत् अधिकं टङ्कनं। तकारः अनन्तरं टकारः, उट्टङ्कनं। धनुस् अधिकं टङ्कारः। सकारः अनन्तरं टकारः, अतः सकारस्य स्थाने शकारस्य आदेशः भवति। अतः धनुष्टङ्कारः। कन्यास् षोडश। सकारः अनन्तरं शकारः, अतः सकारस्य स्थाने शकारस्य आदेशो भवति। अतः कन्यास् षोडश। बालिकास् षोडश।
सकारः अनन्तरं शकारः षोडश स्पेलिङ्ग् अस्तु बालिका षोडश अस्तु वा जष्ट्वं सारी एकनिमिषम् एकनिमिषम् कुत्र गच्छति अस्तु अस्तु बृहत् छत्रं बृहत् छत्रं बृहत् किं सन्धि किं शुत्वा शुत्वा सन्धि तकारः अनन्तरं चकार। च-वर्गः अस्ति अतः श्चुत्वसन्धि भवति बृहत् छत्रं सम्यक् तट्टिका तट्टिका ष्टुत्वसन्धि ष्टुत्वसन्धि बहु सम्यक् तट्टिका दलाषष्ट षट् सारी दलाषट् दलाषट् ष्टुत्वसन्धिः भवति ष्टुत्वसन्धि भवति सम्यक् सकारस्य स्थाने शकारस्य आदेशः अनन्तरं रामशालाम् अत्र किं भवति राम कोदिनि रामशालां श्चुत्वं वा ष्टुत्वं वा सन्धि किमत्र न श्रूयते ष्टुत्वं भगिनि ष्टुत्वं वा अत्र अहं सम्यक् न अवगच्छामि भगिनि न सकारः अस्ति अनन्तरं शकारः अस्ति किल किं सन्धिः किं भवति तत्र रामशालाम् इति आगच्छति किल शकारः कुत्र आगच्छति ष्टुत्वं वा ष्टुत्वं वा न जानामि भगिनि ष्टुत्वं किल in name itself you have no ष्टुत्वं शकारः सकारः अत्र पश्यतु सकारः अनन्तरं शकारः सकारः शकारः शकारस्य अनन्तरं शकारः भवति चेत् सकारस्य स्थाने शकारः ष्टुत्वं भवति चेत् किं भवति सकारः अनन्तरं शकारः भवति चेत् सकारस्य स्थाने शकारः भवति अतः ष्टुत्वमेव नाम पश्यतु तादृशं उच्चारणमपि अहं सम्यक् न वक्तुं शक्नोमि भगिनि ष्टुत्वमेव कथं ष्टुत्वं अत्र सत् गुणः तद् ष्टुत्वमेव सम्यक् न सारी जष्ट्वमत्र तकारः अस्ति अनन्तरं ग अस्ति ग कुत्र आगच्छति वर्गस्य तृतीयवर्गः ग वर्गस्य तृतीयवर्गः तृतीयाक्षरम् अतः
सद्गुणः इति जष्ट्वं भवति अत्र। जस्त्वं भवति आमाम् अस्तु तत् ज्वलति तकारः अनन्तरं जकारः तकारः जकारः तज्ज्वलति सम्यक् तज्ज्वलति आम् शुत्वं अत्र शुत्वं तज्ज्वलति इति ज्वलति प्रथमे जष्ट्वम् आगच्छति अनन्तरमेव श्चुत्वं भवति किल प्रथम किं भवति तत् ज्वलति जकारः मृदुव्यञ्जनमस्ति अतः तद् ज्वलति इति भवति तत् जष्ट्वम् अस्ति अनन्तरं दकारस्य स्थाने जकारः दकारः तृतीयः वर्णः त वर्गे जकारः तृतीयः वर्णः च वर्गे अतः दकारस्य स्थाने जकारः आगच्छति तत् श्चुत्वं भवति तज् ज्वलति अस्तु परीक्षा में विवरणं परीक्षा मध्ये अपि भवती निश्चयेन लेखनीयं जष्ट्वम् अनन्तरं जष्ट्वं देन् कमा श्चुत्वम् इति धनुस् टङ्कारः सकारः अनन्तरं टकारः किं धनुष् टङ्कारः श्टुत्व एव चक्रिण्ढौकसे ढकारः कुत्र आगच्छति नकारः वर्गे इञ्ज् नकारः न भगिनी नकारः ष्टुत्वसन्धि तत् किं भवति ष्टुत्वसन्धि मध्ये नकारः किं भवति नकारस्य स्थाने नकारः नकारः अत्र चक्रिण्ढौकसे मरुत् चलति श्चुत्वसन्ति मरुत् चलति सम्यक् नदत् डमरुकम् नदड्डमरुकं ष्टुत्वसन्ति जष्ट्वं भवति अनन्तरं श्चुत्वं भवति ष्टुत्वं भवति नदद् डमरुकम् इति जष्ट्वम् अनन्तरं डकारस्य स्थाने किं भवति डकारः आगच्छति नदद् डमरुकं नदड् डमरुकम् इति अस्तु वा अनन्तरं विच्छेदनं कुर्मः असकृत् टङ्कनं किं भवति अत्र सम्यक् असकृत् टङ्कनं सम्यक् असकृत् तकारम् अनन्तरं टकारः तकारस्य स्थाने टकारः आगच्छति अतः असकृत् टङ्कनम् इति विष्णुस् चालयति सम्यक् विष्णुस् चालयति सट् टिप्पणी सट् इट् अस्ति सट् टिप्पणी सट् प्लस् टिप्पणी गच्छति वा सत् अधिकं टिप्पणी सञ्जयः very favorite question of your Samskrita Bharati. Sanjayah. सत् प्लस् जयः सन् प्लस् जयः नकारः त वर्गस्य अन्तिमवर्णः किं भवति नकारः ओके नकारः नकारस्य स्थाने इञ्ज् आगच्छति सन् अधिकं जयः क्लियर् जकारः कुत्र भवति
च वर्गे आगच्छति. नकारः त वर्गे भवति. त वर्गे पञ्चम अक्षरं भवति नकारः. अतः च वर्गस्य पञ्चम अक्षरं किं भवति? ञ. अतः सञ्जयः इति. क्लियर्? स्पष्टं वा न वा? जस्त्वसन्धिः भगिनि. न भगिनी, श्चुत्वमेव, श्चुत्वसन्धि. त वर्गः. पश्यतु अत्र नकारः कुत्र आगच्छति? नकारः कम्स् इन् त वर्गं, रैट्? त थ द ध न. As the fifth letter it comes. Nakarah is the fifth letter of the ta vargam. The next letter is ja. Ja comes in cha vargam. Correct? So cha vargasya. So in the cha vargam, what is the fifth letter? Cha, cha, ja, jha, nya. Correct? So in place of na, we will have nya. That is Chutvam, right? In place of Nakaraha, we will have the fifth letter of the Cha Vargaha. That is what we have been doing for so long, no? Sat Tippani, it was there. Takaraha, then Takaraha was there. So because Ta is the first letter of the Ta Vargam. That is why instead of Ta, we put Ta. Right? Similarly, Nakaraha is the fifth letter of the Ta Vargam. So we have to put the fifth letter of the Cha Vargam here. That is why in place of Nakaram, we will be putting Inj. So Sanjayaha it becomes. Okay, ma? Next. Sach Shaktihi. Now you say. Sat plus Shakti. Very good. Plus Shakti. Sat plus Shakti. Shutva Sandhi. Very good. Why did we put Chakara here? Because first letter of the Cha Vargam. Cha Vargam. Because Ta is the first letter of the Ta Vargam. So we are putting the first letter of the Cha Vargam here. Okay. Anyat Chatram. Anyat Chatram. Samyak. Anyat Chatram. What sandhi is this? Chutva. Chutvam only. Sharad Dambaraha. Sharad Dambaraha. Sharat plus Dambarah, Adikam Dambarah. Shtutva Sandhi. Shtutvam. Jashva Sandhi. And then Jashtvam, and then only this is coming. So here it is reverse order. Sharad Dambaraha. So Dakara is there. That is the Vargiya Vyanjanam. Then we have Dakara. Okay. So what is happening here? We will have the third letter of that Vargam. Right. So what is happening here? It has become Sharad Dambaraha. Then Sharad is becoming Sharat Dambaraha by first Chutvam and then Jashtvam. Okay. Tad Jivanam. Tat plus Jivanam. Tat plus Jivanam. Okay. Then Shtutva Sandhi. which one, ma? Tad Jivanam. Tad Jivanam. Yes. Here again the same thing. Chutvam, Jashtvam. Both are happening. Okay. Udgachati. What will come? Udgachati. What
happened? Ut plus gachati. Ut plus gachati. Very good. What is this sandhi? Shutva. How shuttvam? How shuttvam? First, Shutva Santi. No. Jashtva Santi plus. Only jashtva. Oh, okay. Ga comes in. Does it come in cha vargam or ta vargam? No. It is ka vargam. Right? So ut gachati. So it is jashtvam only. One more and then we'll stop. Tat jnanam. Tat plus jnanam. Very good. Now tell me what sandhi. Shtutva santi. This is shtutva sandhi. Shtutva. Shtutva sandhi. Again here you have the jashtva sandhi Also. Then only you get the tat jnanam. Okay. So I hope this is clear to you all. Spashtamba, you need to practice a little bit, then you will come to know this better. Try again and again, even if it is the same word, no problem. But keep trying. There are some exercises in the book also. So you try all those exercises. You will be very clear with the sandhi part. You have to keep practicing as we are doing. Now we have done 3 sandhis. Jashtvam, Shchutvam, Shtutvam. So we have done 3. All the 3 you start practicing. Okay. When you practice, you come to know better. Okay. Let me wind up the class here. Sarve bhavantu sukhinah, sarve santu niramayah, sarve bhadrani pashyantu, ma kaschid dukkha bhag bhavet. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om.